श्री हरये नमः श्री हरये नमः श्रीहरये नमः अथ दशमः सर्गः मन्दोदरीदर्शनं तत्र दिव्योपमं मौक्यं स्फाटिकं रत्नभूषितम् अवेक्षमानो हनुमान् ददर्शशयनासनं दान्तकाञ्चनचित्राङ्गैर् वैडोर्यैश्च वरासनैः महार्हास्तरणोपेतैः उपपन्नं महादनैः तस्य चैकतमे देशे विभूषितं ददर्शपाण्डरं छत्रं ताराधिपतिसन्निभं जातरूपपरिक्षिप्तं चित्रबोनुसमप्रभम् अशोकमाला विततं ददर्शपरमासनं वालव्यजनहस्ताभिर्विज्यमानं समन्ततः गन्धैश्च विविधैर्जुष्टं वरदूपेन दूपितं परमास्तरणास्तीर्णम् आविकाजिनसंवृतं दामभिर्वरमाल्याणां समन्तादुपशोभितम् तस्मिञ्जीमूतसङ्काशं प्रदीप्तोत्तमकुण्डलं लोहिताक्षं महाबाहुं महारजतवाससं लोहितेनानुलिप्ताङ्गं चन्दनेन सुगन्धिना तोयदं सदडिद्गणं वृतमाभरणैर्दिव्यैः सुरूपं कामरूपिनं। सवृक्षवणगुल्माड्यं प्रसुप्तमिव मन्दरं क्रीडित्वा परतं रात्रौ वराभरणभूषितं प्रियं राक्षसकन्यानां राक्षसानां सुखावघं पीत्वाप्युपरतं चापि ददर्श समः बास्वरे शयने वीरं प्रसुप्तं राक्षसादिपम् निश्वसन्तं यता नागं रावणं वा नरर्षभग आसात्यपरमोद्विग्नः सोपासर्पत् सुबीतवत् अतारोहणमासाद्य वेदिकान्तरमाश्रितः क्षीबं राक्षसशार्दूलं प्रेक्षते स्म महाकपिः सुशुभे राक्षसेन्द्रस्य स्वपतशयनोत्तमं गन्धहस्तिनि संविष्टे यथा प्रश्रवणमहत् काञ्चनाङ्गदनद्दौ च ददर्शसमहात्मनः विक्षिप्तौ राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ ऐरावदविशानाक्रैर् आपीडनकृतव्रणौ वज्रोल्लिखितपीनांसौ विष्णौ पीनौ समसुजातांसौ सङ्गतौ बलसंयुतौ सुलक्षणनकाङ्गुष्टौ स्वङ्गुलीतललक्षितौ संहतौ परिगाकारौ वृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षाविवोरगौ सशक्षतजकल्पेन सुशीतेन सुगन्धिना चन्दनेन परार्ध्येन स्वनुलिप्तौ स्वलङ्कृतौ उत्तमस्त्रीविमृदितौ गन्धोत्तमनिषेवितौ यक्षपन्नगन्धर्व देवदानवराविनौ ददर्शसकपिस्तस्य बाहूशयनसंस्थितौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव ताभ्यां सपरिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभेचलसङ्काशः शृङ्गाभ्यामिव मन्दरः चूतपुन्नागसुरभिगी वकुलोत्तमसंयुतः मृष्टान्नरससंयुक्तः पानगन्धपुरस्सरः तस्य राक्षससिंहस्य निश्चक्राममहामुखात् शयानस्य विनिश्वासः पूरयन्निव तद्गृहं मुक्तामणिविचित्रेण काञ्चनेन विराजितं मुकुटेनापवृत्तेन कुण्टलोज्ज्वलिताननं रक्तचन्दनदिग्धेन तथाहारेण शोभिना पीनायतविशालेन वक्षसाभिविराजितं पाण्डरेणाभविद्येन क्षौमे न क्षतजे क्षणं महार्हेण सुसंवीतं पीतेनोत्तमवाससा माशराशीप्रतीकाशं निश्वसन्तम्बुजङ्गवत् गाङ्गे महति तो यान्ते प्रसुप्तमिव कुञ्जरं चतुर्भिः काञ्चनैर्दीपैः दीव्यमान चतुर्दिशं प्रकाशीकृतसर्वाङ्गं मेघं विद्युद्गणैरिव पादमूलगताश्चान्य ददर्श सुमहात्मनः पत्नीस्सप्रियभार्यस्य तस्य रक्षः पतेर्गृहे